नमो नमो बंधवः सिद्धांत कौमुद्याः तिङन्त प्रकरण पाठे श्रोतॄणां स्वागतम् अस्ति। विगते पाठे गुपु रक्षणे इति धातोः लिटि लकारे प्रक्रिया प्रदर्शिता रूपाणि च निगदितानि। लटि लकारे प्रक्रिया पूर्वकं रूपाणि सर्वाणि निगदितानि। अद्य लिटि लकारे अन्येषु च लकारेषु प्रक्रिया अपि प्रदर्शनीया रूपाणि च वक्तव्यानि। प्रथमं लिटि लकारे उच्यते। लिट् लकारः आर्धधातुक लकारोऽस्ति। आर्धधातुक विवक्षायां गुपु धूप विच्छि पणिपनिभ्य आयः इति सूत्रेण उक्तः य आय प्रत्ययः स आय प्रत्ययः विकल्पेन विधीयते। विकल्प विधानार्थं सूत्रमस्ति आयादय आर्धधातुके वा। सूत्रस्य अर्थः अस्ति आर्धधातुक विवक्षायाम् आयादयो वा स्युः। सूत्रे आयादयः इति प्रथमा बहुवचनान्तं पदम् अस्ति। आर्धधातुके इति सप्तम्येकवचनान्तं वा इति अव्ययं त्रीणि पदानि सन्ति। तत्र आयादयः इति पदे आय आदिः येषां ते आयादयः इति बहुव्रीहिः वर्तते। आय प्रत्ययः केषाम् आदिः वर्तते? आय प्रत्ययानन्तरं प्रत्ययः उक्तः अस्ति इयङ्, तदनन्तरं णिङ्। एते त्रयः प्रत्ययाः सन्ति। त्रयाणाम् आदिः अस्ति आयः। अतः आयादयः इति शब्देन आय प्रत्ययः, इयङ् प्रत्ययः, णिङ् प्रत्ययश्च इति त्रयः प्रत्ययाः गृह्यन्ते। आयादयः अर्थात् आय, इयङ्, णिङ् एते त्रयः प्रत्ययाः। आर्धधातुके अत्र या सप्तमी वर्तते सा वैषयिकाधिकरणे वर्तते। विषय सप्तमी इत्युच्यते। अतः आर्धधातुके इत्यस्य अर्थो भवति आर्धधातुक प्रत्यय विवक्षायाम्। आर्धधातुक विषये अर्थात आर्धधातुक प्रत्यय विवक्षायाम्। यदा आर्धधातुक प्रत्यय विवक्षा स्यात् तदा गुपु धूप विच्छि पणिपनिभ्य आयः ऋडिते रियङ् कमेर्णिङ् इति त्रिभिः सूत्रैर्विहिताः ये आयादयः त्रयः प्रत्ययाः सन्ति ते वा विकल्पे न भवन्ति, भवन्ति च न भवन्ति। अतः द्विविधं रूपं भवति। आय प्रत्ययान्तस्य धातोः एकं रूपम्, आय प्रत्ययाभावे द्वितीयं रूपम्। एवं इयङ् विषये अपि णिङ् विषये अपि ज्ञातव्यम्। सूत्रस्य अस्य अर्थः स्पष्टतया अवगतः। आयादय आर्धधातुके वा अस्य सूत्रस्य अर्थः अस्ति आर्धधातुक विवक्षायाम् आयादयो वा स्युः। लिट् लकारः आर्धधातुक लकारः अस्ति। लिट् च इति सूत्रेण आर्धधातुक संज्ञा भवति। लिडादेशस्तिङ् आर्धधातुक संज्ञो भवति। अतः लिट् लकार विवक्षायां लकारागमनात् प्रागेव यदा अस्माभिः धातोः
लिट् लकारः विवक्ष्यते तदा गुपु धूप विच्छि पणिपनिभ्य आयः इति सूत्रेण नित्यं प्राप्तम् आय प्रत्ययं बाधित्वा आयादय आर्धधातुके वा इति सूत्रेण आय प्रत्ययो विकल्पे न भवति। आय प्रत्यये सति तस्य आर्धधातुकत्वात् तस्मिन् परे लघुपधस्य गुप धातोः उगन्त लघुपधस्य च इति सूत्रेण उपधा गुणे उकारस्य ओकारे गोप आय वर्ण सम्मेलने गोपाय गोपाय इत्यस्य सनाद्यन्ता धातवः इति सूत्रेण धातु संज्ञायां तस्मात् धातोः रूपाणि साधनीयानि लिटि लकारे। आय प्रत्यया भावे गुप इति धातोः अपि रूपाणि साधयितव्यानि। प्रथमम् आय प्रत्ययान्तस्य गोपाय धातोः रूपं साधयितुम् उच्यते। गोपाय धातोर् परोक्षे लिट् इति सूत्रेण लिटि लकारे समुत्पन्ने गोपाय ल इत्यत्र धातोः आम् प्रत्ययो विधीयते। तदर्थं सूत्रमस्ति कास् प्रत्ययादाम मन्त्रे लिटि इति। सूत्रेऽस्मिन् कानि पदानि सन्ति? कास् प्रत्ययात् इति एकं पदं, काश्च प्रत्ययश्च इति कास् सहितः प्रत्ययः कास् प्रत्ययः एवं वा समासो विधेयः। अथवा द्वन्द्वे समाहार द्वन्द्वो विधातव्यः। काश्च प्रत्ययश्च तयोः समाहारः कास् प्रत्ययम् तस्मात् कास् प्रत्ययात्। अथवा मध्यम पदलोपी समासो विधेयः। कास् सहितः प्रत्ययः कास प्रत्ययः तस्मात् कास् प्रत्ययात्। पंचम्यक वचनान्तं पदम्। अग्रे वर्तते आम् प्रथमैक वचनान्तं। तदग्रे अमन्त्रे लिटि इति द्वयम् अपि पदं सप्तम्यक वचनान्तम्। एवं च सूत्रस्य अस्य अर्थो भवति कास् इति धातुः वर्तते काश्री शब्दकुत्सायां कास धातोः प्रत्ययात् प्रत्यय शब्देन तदन्ताः ग्राह्याः प्रत्यय ग्रहणे तदन्तग्रहणं प्रत्ययान्तेभ्यश्च धातुभ्यः प्रत्ययान्ताः ये धातवः यथा आय प्रत्ययान्ताः धातवः तथैव अणिच् प्रत्ययान्ताः अणिङ् प्रत्ययान्ताः क्यच् काम्यच् क्यस् इत्यादि प्रत्ययान्ताः ये धातवः। तेभ्यः धातुभ्यः आम् स्यात् लिटि लकारे। यथा आम् विधायकं सूत्रं पूर्वमुक्तम् इजादेश्च गुरुमतो नृच्छः इजादिर्यो गुरुमान् तस्मात् धातोः आम् प्रत्ययो भवति। तथैव अनेन सूत्रेण आम् प्रत्ययो भवति। कस्मात् भवति? कास धातोर्भवति किंच प्रत्ययान्तात् धातोर्भवति। लिटि लकारे परे सति। न तु मंत्रे अमंत्रे मंत्रे न वेदे न भवति। अत्र उक्तं कास धातोः आम् प्रत्ययो भवति प्रत्ययान्ताच्च धातोः आम् प्रत्ययो भवति। किन्तु औपदेशिकाः केचन धातवः सन्ति अनेकाच तेभ्योऽपि धातुभ्यः आम् प्रत्ययः लिटि लकारे इष्टः वर्तते। यथा चकाश्री दीप्तौ चकास् धातुः अनेकाच अस्ति। जाग्री निद्राक्षये जाग्री धातुः अनेकाच वर्तते। तो एतादृशेभ्यः औपदेशिकेभ्यः अनेकाज्भ्यो धातुभ्यः
आम प्रत्ययः इष्टः वर्तते, परंतु सूत्रेण अनेन तु भवितुं नार्हति। यतो हि सूत्रमिदं कासधातोः करोति, आम प्रत्यय विधानं प्रत्ययान्तात् धातोः करोति। चकाश्री जागृ प्रभृति धातवः प्रत्ययान्ताः न सन्ति, औपदेशिकाः सन्ति। अतः तेभ्यः आम प्रत्यय विधानं कथं स्यात्? किंच प्रत्ययान्तात् धातोः आम प्रत्ययः इत्युच्यते, तदा अ इव आचरति इत्यस्मिन्नर्थे अ इति प्रातिपदिकात् आचारे अर्थे सर्वप्रातिपदिकेभ्यः क्विब् वा वक्तव्यः इति वार्तिकेन क्विपि प्रत्यये तस्य सर्वापहारी लोपे प्रत्ययलक्षणेन क्विबन्तत्वात् अ इति शब्दस्य धातुसंज्ञायां तस्मात् धातोः लिटि आम प्रत्ययः प्राप्तो भविष्यति। स तु नेष्टः इति व्याख्याकाराः व्याचक्षते। यत्र आम प्रत्ययः इष्टः तत्र न सिद्ध्यति, यत्र आम नेष्टः तत्र प्राप्नोति। अतः किं कर्तव्यम् उच्यते, अत्र वार्तिककृता वार्तिकं विहितं कास्यनेकाज् ग्रहणं कर्तव्यम् इति वार्तिकम् अस्ति। अस्य वार्तिकस्य अर्थः कः? अर्थं स्पष्टीकरोति ग्रन्थकारः। अस्य वार्तिकस्य अर्थः अस्ति सूत्रे कास् प्रत्ययादामो मन्त्रे लिटि इति सूत्रे प्रत्यय ग्रहणम् अपनीय, प्रत्यय शब्दः सूत्रे वर्तते, स अपनेतव्यः बहिष्कार्यः। तस्य स्थाने तत् स्थाने अनेकाच इति वाच्यम्। प्रत्ययात् इत्यस्य स्थाने अनेकाचः इति कर्तव्यम्। तर्हि सूत्रस्य स्वरूपं भविष्यति कासनेकाच आम मन्त्रे लिटि। ज्ञातम्? तर्हि सूत्रस्य अर्थः भविष्यति कास धातोः अनेकाचश्च धातुः। यो धातुः अनेकाच स औपदेशिको वा स्यात् प्रत्ययान्तो वा स्यात्। यह धातुः अनेकाच वर्तते। चकास धातुः अनेकाच अस्ति, तस्मात् भविष्यति। जागृ धातुः अनेकाच वर्तते, अतः प्रत्ययान्तत्वाभावेपि तस्मात् धातोः आम भविष्यति लिटि। अयः प्रत्ययान्तः अस्ति किन्तु अनेकाच नास्ति, तस्मात् धातोर् न भविष्यति। यथा अ इव आचरति इति विग्रहे अशब्दात् क्विपि क्विबन्तो यो धातुः अधातुः सः प्रत्ययान्तत्वे सत्यपि अनेकाच नास्ति, अतः तस्मात् धातोः आम न भविष्यति इति इष्टं सिद्धं भवति वार्तिकेन। अत्र प्रत्ययान्तः अनेकाच धातुः वर्तते, गोपाय धातुः। आय प्रत्ययान्तः अस्ति, अनेकाच अस्ति। अत्र त्रयः अचः सन्ति, गो ओकारः, पा आकारः, य अकारः। अनेकाच यो धातुः गोपाय इति प्रत्ययान्तो धातुः, तस्मात् लिटि परे आम प्रत्ययो भवति। तदा रूपं भवति गोपाय आम। अत्र आमः आर्धातुक संज्ञा अस्ति। आर्धातुकं शेषः तिङ्क्षिद्भ्यः अन्यः धातुरिति विहितः प्रत्ययः आर्धातुक संज्ञको भवति। तस्मिन् आर्धातुके आमि प्रत्यये परे गोपाय इति धातोः अकारस्य अन्त्यस्य अकारस्य लोपार्थं सूत्रं
उच्यते अतो लोपः। यद्यपि अत्र दीर्घे कृतेपि गोपायाम इति रूपं सिद्ध्यति, परन्तु न्याय्यत्वात् सूत्रं यदस्ति अन्यत्र प्रवृत्त्यर्थं तत् सूत्रम् अत्रापि घटते, अतः अत्रैव तत् सूत्रं योजनीयं सूत्रमस्ति अतो लोपः। अनेन गोपाय इति धातोः अकारस्य लोपो विधातव्यः। प्रथमं सूत्रस्य अर्थो वक्तव्यः। अतो लोपः इति सूत्रं वर्तते आर्धधातुके इति सूत्राधिकारे। अतः उच्यते आर्धधातुके इत्यधिकृत्य। अधिकार सूत्रमिदं वर्तते। अधिकार सूत्रस्य स्वतन्त्रा वृत्तिर्न भवति, स्वतन्त्रः स्वकीयः अर्थो न भवति, अधिकारो भवति। परत्र अनुवृत्त्यर्थं आर्धधातुके इति यत् सूत्रम् अधिकार सूत्रं तस्य अधिकारे सूत्रं वर्तते अतो लोपः। अतो लोपः इति सूत्रे आर्धधातुके इति पदम् अनुवर्तते। तच्च पदम् अत्र आवर्तते अपि। प्रथमम् अनुवर्तते अनन्तरम् आवर्तते। आवर्तनीयं पदं वारद्वयम् उच्चारणीयम्। आर्धधातुके पुनः आर्धधातुके। किंच अतो लोपः इति सूत्रे अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिक लोपो झलिक्ङिति इति सूत्रात् एकदेशानुवृत्त्या अनुदात्तोपदेश इति समस्ते पदे यह उपदेश शब्दः अस्ति तस्य एकदेशानुवृत्त्या अनुवृत्तिर्भवति। एकदेशानुमत्या अनुवृत्तिर्भवति। क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषया। उपदेश पदस्य अनुवृत्तौ एकम् आर्धधातुके इति पदं तत्र उपदेशे इत्यत्र अन्वेति। आर्धधातुकं यः उपदेशः तस्मिन् आर्धधातुकोपदेशे इति अर्थः जातः। द्वितीयं यत् आर्धधातुके पदं तत् लोपे परनिमित्तम् अस्ति, तत्र निमित्त सप्तमी वर्तते। अतो लोपः इति सूत्रे पदद्वयम् अस्ति, अतः इति एकं षष्ठेकवचनान्तं, लोपः इति प्रथमैकवचनान्तम्। एवं प्रकारेण सूत्रस्य अर्थो भवति आर्धधातुकोपदेश काले यद अकारान्तं तस्य अकारस्य लोपः स्यात् आर्धधातुके परे। आर्धधातुके पदस्य आवृत्तेः फलं ज्ञातम्, एकं लोपे निमित्तम्, अपरं च उपदेशे इत्यत्र अन्वितम्। आर्धधातुकोपदेश काले आर्धधातुक संज्ञकस्य प्रत्ययस्य यः उपदेशः तस्मिन् उपदेश काले प्रकृतिभूतं यत् अकारान्तं तस्य अवयवस्य अकारस्य लोपो भवति, लोपः स्यात्। कदा भवति? आर्धधातुके परे सति। परनिमित्तम् अस्ति आर्धधातुकम्। अत्र अतो लोपः इति सूत्रं घटयतु। किं रूपम् अस्ति? कोपाय आम्। अत्र आर्धधातुक संज्ञकः प्रत्ययः अस्ति आम्। तस्य उपदेश काले आम् प्रत्यय विधान काले यत् अकारान्तं तत् किमस्ति? गोपाय। गोपाय इति अकारान्तम् अस्ति, आय प्रत्ययः अकारान्तः अस्ति। तो आर्धधातुकोपदेश काले आम प्रत्ययोपदेश काले यत् अकारान्तं रूपं गोपाय इति तस्य अकारस्य तस्य अन्त्यः अवयवः यः अकारः तस्य अकारस्य लोपः स्यात्, लोपो भवति आर्धधातुके परे। परम् अस्ति आर्धधातुकं किम्? आम्। आम् प्रत्ययः आर्धधातुक संज्ञकः परः अस्ति, तस्मिन् परे
गोपाय इति यत् अकारान्तम यत् आर्धातुकोपदेश काले अकारान्तं वर्तते तस्य अकारस्य लोपो भवति। ज्ञातं? गोपाय आम इत्यस्यां दशायां आमि प्रत्यये परतः गोपाय इति अकारस्य लोपो जातः। लोपे कृते गोपाय इति यकारान्तम् अग्रे आम इति वर्तते, वर्ण सम्मेलने गोपायाम इति रूपं भवति। आमः इति आमः परस्य लिटः लुग् भवति। लिटो लुकि पुनः आमन्तात् अनुप्रयोगाः भवन्ति। क्रेलिट्, गोलिट्, अस्लिट् क्रिञ्चानुप्रयुज्यते लिटि इति सूत्रेण। त्रयाणाम् अनुप्रयोगे यदा क्रीलिट् इत्यस्य अनुप्रयोगः तदा लिटि लकारे क्रि धातोः रूपाणि साधयित्वा गोपायाम् इत्यनेन सह तानि रूपाणि योजनीयानि। एवं च क्रीलिट् इत्यनुप्रयोग पक्षे रूपाणि भवन्ति गोपायाञ्चकार मकारस्य अनुस्वारे परसवर्णे गोपायाञ्चकार गोपायाञ्चक्रतुः गोपायाञ्चक्रुः गोपायाञ्चकर्थ गोपायाञ्चक्रतुः गोपायाञ्चक्र गोपायाञ्चकार गोपायाञ्चकर गोपायाञ्चक्रीडिव गोपायाञ्चक्रीडिम। गोलिट् इत्यनुप्रयोग पक्षे गोपायां बभूव गोपायां बभूवतुः गोपायां बभूवुः गोपायां बभूविथ गोपायां बभूवथुः गोपायां बभूव गोपायां बभूव गोपायां बभूविव गोपायां बभूमिमान्। अस्लिट् इत्यनुप्रयोग पक्षे गोपाया मास गोपाया मासतुः गोपाया मासुः गोपाया मासिथ गोपाया मासतुः गोपाया मास गोपाया मास गोपाया मासिव गोपाया मासिम इति रूपाणि जातानि आम प्रत्यय पक्षे। किंतु यदा आम न भवति तदा तदा गुप धातोः लिटि लकारे रूपाणि साधनीयानि। गुप धातोः लिटि लिटि लिटः स्थाने तिवादिषु आदेशेषु जातेषु तिवादेशस्य आर्धातुकत्वात् शपः अभावे लिटि धातोरनभ्यासस्य इति धातोः गुप शब्दस्य द्वित्वे गुप गुप ति तिपः स्थाने तिवादीनां स्थाने नलादिषु आदेशेषु जातेषु तिपः स्थाने नल अनुबन्धलोपः अकारः अवशिष्यते। गुप गुप अ पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे हलादिशेषे गु गुप अ गकारस्य कुहोश्चु इति चुत्वे जु गुप अ जकारस्य अभ्यासे चर्च इति जस्त्वे जु गुप अ णलि परे उकारस्य गुणे उकारे जु गोप अ वर्ण सम्मेलने जु गोप अ। अतुसी उसी च कित्वात् गुणो न भवति। असंयोगाल् लिट् इति कित् संज्ञा वर्तते। अतः गुणाभावे रूपं भवति। द्विवचने जुगुपतुः बहुवचने जुगुपुः। मध्यम पुरुषैक वचने थलि थलः बलाद्यार्धातुकत्वात् नित्यम् इडागमे प्राप्ते आर्धातुकस्य बलादेः इत्यनेन तम बाधित्वा धातोः ऊदित्वात् स्वरतिसु तिसूयति भूयूदितो वा इति सूत्रेण इडागमो भवति विकल्पेन। इडागम पक्षे स्थली परे धातोः उपधायाः गुणे जुगोपिथ इति रूपम्। इड भावे जुगोप्थ इति रूपम्। स्थली रूपद्वयम्। मध्यम पुरुष द्विवचने अथुसी जुगुपथुः। मध्यम पुरुष बहुवचने तस्य स्थाने अ इत्यादेशे किं रूपं भवति जुगुप। उत्तम पुरुषैक वचने
णलि जुगोप द्विवचने बहुवचने च वसः व आदेशे मसः म इति आदेशे तयोः वलाद्यार्धातुकत्वात् नित्यम् इडागमं बाधित्वा उदित्वात् विकल्पेन इडागमे इडागम पक्षे जुगुपि व जुगुपि म इडागमा भावे जुगुप व जुगुप म एवं प्रकारेण रूपाणि भवन्ति। लिटि लकारे सर्वाणि रूपाणि साधितानि तानि रूपाणि कानिचित् अत्र लिखितानि वर्तन्ते। गोपायां चकार त्रिलिट् इत्यनुप्रयोगे, गोपायां बभूव भूलिट् इत्यनुप्रयोगे, गोपायामास अश्लिट् इत्यनुप्रयोगे। आम प्रत्ययाभावे जुगोप जुगुपतुः उदित्वात् वेट् मध्यम पुरुषैक वचने जुगोपिथ जुगोप्थ एवमेव उत्तम पुरुष द्विवचने बहुवचने च जुगुप्व जुगुप्म इति रूपाणि भवन्ति। अद्य एकस्यैव लकारस्य रूपाणि ज्ञातानि। अग्रिमे पाठे अन्येषां लकाराणां रूपाणि वक्तव्यानि। अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।